ප්‍රථම නමෝ අරිහන්තනේ ද්විතියා සිද්ධ ජගදීස් ආචාර්යවදාය නමෝ සාදු නමෝසිස් දුරාවනම් රසුරණ කිරීට කෝටි ශලග්න රත්න කිරණ චවිදෘෂරාග්‍රි ප්‍රශ්වේතතා කමල මුක්තමපි ප්‍රකෘෂ්ඨේ භක්තාජලේ ජිනපති බහුද්‍රා විසෙන්තේ. ඕම් ්‍රීම් ශ්‍රීමන්තම් භගවන්තම් කෘපාල් සංතම් විශ්වාදී මහාවීර පරයන් චතුර්විශන්ති તીර්ථංකර પરમ દેવ માધ્યાદિ જંબુદીપે સુમેરુ દક્ષિણ ભાગે ભરત ક્ષેત્ર આર્યખંડે ભારત દેશે ગુજરાત પ્રાંતે અમદાવાદ નગરી 16 વિસ્તારે શ્રી 1008 મૂળનાયક પારસનાથ દિગંબરજી મંદિરે માસમ માસે ઉત્તમ માસે શ્રેષ્ઠ માસે કૃષ્ણ પક્ષે આ દસમને મક્ષર માસે કૃષ્ણ પક્ષે આ દસમને શુક્રવાર શુક્રવારના શુદ્ધિને મુનિ આર્જિકા શ્રાવક શ્રાવિકા નામ सकल कर्म क्षयार्थाय भगवान के ऊपर पवित्र जलाभिषेकम करोमि। स्वान की जय। ओम नमः सिद्धेभ्य ओम नमः सिद्धेभ्य ओम नमः सिद्धेभ्य श्री वीतरागाय नमः। ओम नमः रते भगवते श्रीमते श्री पार्श्व तीर्थंकराय द्वादश परमिष्ठाय शुक्ल ध्यानाय पवित्र स्वर्गीय सोमय सिद्धाय बुद्धाय परमात्माने परम सुखाय त्रिलोक्य महिव्याप्ताय संसार चक्र परिमर्दनाय अनंत दर्शनानंद ज्ञानाय अनंत वीर्य अनंत सुखाय सिद्धाय बुद्धाय परमात्माने परम सिद्धाय बुद्धाय त्रिलोक्य वंशकराय सत्य ज्ञानाय सत्य परमाय धरंधर बड़ा मंडल मंडिताय ऋषि आर्जिका श्रावक श्राविका चतुर्पद सर्व विनाशनाय घाती कर्म विनाशनाय अघाती कर्म विनाशनाय अप्पाय अस्माका छिनछिन्दे बिनबिन्दे प्रत्यो चिंदी बिंबिंदी अधिकामं चिंदी बिंबिंदी रतिकामं चिंदी बिंबिंदी क्रोधं चिंदी बिंबिंदी अग्निं चिंदी बिंबिंदी सर्वशत्रुं चिंदी बिंबिंदी सर्वसर्गं चिंदी बिंबिंदी सर्वविघ्नं चिंदी बिंबिंदी सर्वभयं चिंदी बिंबिंदी सर्वराजभयं चिंदी बिंबिंदी सर्वचोरभयं चिंदी बिंबिंदी सर्वदुष्टभयं चिंदी बिंबिंदी सर्वदिग्भयं चिंचिंदी बिंबिंदी सर्वमात्मचक्रभयं चिंचिंदी बिंबिंदी सर्वपरमंत्रां चिंचिंदी बिंबिंदी सर्वसुरोगं चिंचिंदी बिंबिंदी सर्वक्षयरोगं चिंचिंदी बिंबिंदी सर्वकुष्ठरोगं चिंचिंदी बिंबिंदी सर्वक्रूरोगं चिंचिंदी बिंबिंदी सर्वनर्मारी चिंचिंदी बिंबिंदी सर्वासमारी चिंचिंदी बिंबिंदी सर्वगोमारी चिंदी बिंबिंदी सर्वमहिष्मारी चिंचिंदी बिंबिंदी सर्वदंडमारी चिंचिंदी बिंबिंदी सर्ववृक्षमारी चिंचिंदी बिंबिंदी सर्वगुलमारी चिंचिंदी बिंबिंदी सर्वपत्रमारी चिंचिंदी बिंबिंदी सर्वपुष्पमारी चिंचिंदी बिंबिंदी सर्वफलमारी चिंचिंदी बिंबिंदी सर्वराष्ट्रमारी चिंचिंदी बिंबिंदी सर्वदेशमारी चिंचिंदी बिंबिंदी सर्वविश्वमारी चिंचिंदी बिंबिंदी सर्ववेताल साकिनी भयम चिंचिंदी बिंबिंदी सर्ववेदनीयम चिंचिंदी बिंबिंदी सर्वमोहनीयम चिंचिंदी बिंबिंदी सर्वकर्माष्टकम चिंचिंदी बिंबिंदी ओम सुदर्शन महाराज चक्र विक्रम तेजो बल शौर्य वीर शांति कुरु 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 सर्व गोकुलानंदम कुरु कुरु। सर्वग्राम नगर खेट कर्वट मटभ पतन द्रोणामुखम सर्वानंदनं कुरु सर्वलोकानंदनं कुरु सर्वदेशानंदनं कुरु सर्वयजमानंदनं कुरु सर्वदुःखम अनान दाद पच पच कुट कुट शीघ्रं शीघ्रं यस्सुखं त्रिषु लोकेषु व्याधि वर्तनं अभयं क्षेमारोग्यं स्वस्तिरस्तु विधीयते। श्री शांतिरस्तु श्रीमस्तु जयस्तु नित्यम आरोग्यरस्तु सर्वेषां पुष्टिरस्तु तुष्टिरस्तु समृद्धिरस्तु कल्याणमस्तु सुखमस्तु अभिवृद्धिरस्तु कुल गोत्र धनधान्यं सदास्तु श्री संधर्म बल आयु आरोग्य ऐश्वर्य अभिवृद्धिरस्तु। ओम ह्रीं हरं नमो संपूर्ण कल्याण मंगल मोक्ष पुरुषार्थवतु। चंद्रप्रभु आशुभूति मल्ली वर्धमान कुसुम शीतल मुनीश्वर नेमिनाथ पार्श्वनाथ इत्येभ्यो नमः। इत्येभ्यो मंत्रेण संजात गंधोक्तारावष्टम। ओम हरं ओम नमो अनंते भगवते श्रीमते प्रक्षिणा से दोषकर्मसाय दिव्य मूर्ते नमः। श्री पार्श्वनाथाय श्री शांतिनाथाय सर्व पाप प्रणाशनाय सर्व विघ्न विनाशनाय सर्व रोगोप मृत्यु विनाशनाय सर्व कर्कट चतुर्भुज विनाशनाय सर्व छाम डामर विनाशनाय सर्वाय शांतिकाय ओम राम ह्रीं ह्रूं रोम रा अश्या उषाय नमः। सर्व देशस्य चतुर्विधि संघस्य तथैव सर्व विश्वस्य शांतिधारा कर्ता श्री सतीशभाई जिमीभाई सतीशभाई मेहता परिवारस्य नूतन गृह प्रवेश में श्री शैलेश कुमार मोहनलाल पूर्णावत परिवारस्य रविंद्र भाई धनंजय सिद्धार्थ सौर्य परिवारस्य उपस्थित भक्तगण परिवारस्य सकल दिगंबर जैन समाजस्य सर्व शांतिं कुरु कुरु सर्व तुष्टिं कुरु कुरु सर्व पुष्टिं कुरु कुरु वसट स्वाहा। संपूजिकानां प्रतिपालकानां यतीन्द्र सामान्य जपोजनन देशस्य राष्ट्रस्य पुरस्य राज्ञं करोतु शान्तिं भगवान् जिनेन्द्र। करोतु शांति भगवान् जिनेन्द्र। करोतु शान्तिं भगवान् जिनेन्द्र। ॐ ओम ह्रीं जगत शांतिदास शांतिनाथाय नमः। सर्वोपद्रव शांतिं कुरु कुरु स्वाहा। श्रीमस्तु जयस्तु नित्यम आरोग्यरस्तु सर्वेषां पुष्टिरस्तु तुष्टिरस्तु समृद्धिरस्तु कल्याणमस्तु सुखमस्तु अभिवृद्धिरस्तु कुल गोत्र धनधान्यं सदास्तु श्री संधर्म बल आयु आरोग्य ऐश्वर्य अभिवृद्धिरस्तु। ओम ह्रीं हरं नमो संपूर्ण कल्याण मंगल मोक्ष पुरुषार्थवतु। चंद्रप्रभु आशुभूति मल्ली वर्धमान कुसुम शीतल मुनीश्वर नेमिनाथ पार्श्वनाथ इत्येभ्यो नमः। इत्येभ्यो मंत्रेण संजात गंधोक्तारावष्टम। ओम हरं ओम नमो अनंते भगवते श्रीमते प्रक्षिणा से दोषकर्मसाय दिव्य मूर्ते नमः। श्री पार्श्वनाथाय श्री शांतिनाथाय सर्व पाप प्रणाशनाय सर्व विघ्न विनाशनाय सर्व रोगोप मृत्यु विनाशनाय सर्व कर्कट चतुर्भुज विनाशनाय सर्व छाम डामर विनाशनाय सर्वाय शांतिकाय ओम राम ह्रीं ह्रूं रोम रा अश्या उषाय नमः। सर्व देशस्य चतुर्विधि संघस्य तथैव सर्व विश्वस्य शांतिधारा कर्ता श्री सतीशभाई जिमीभाई सतीशभाई मेहता परिवारस्य नूतन गृह प्रवेश में श्री शैलेश कुमार मोहनलाल पूर्णावत परिवारस्य रविंद्र भाई धनंजय सिद्धार्थ सौर्य परिवारस्य उपस्थित भक्तगण परिवारस्य सकल दिगंबर जैन समाजस्य सर्व शांतिं कुरु कुरु सर्व तुष्टिं कुरु कुरु सर्व पुष्टिं कुरु कुरु वसट स्वाहा। संपूजिकानां प्रतिपालकानां यतीन्द्र सामान्य जपोजनन देशस्य राष्ट्रस्य पुरस्य राज्ञं करोतु शान्तिं भगवान् जिनेन्द्र। करोतु शांति भगवान् जिनेन्द्र। करोतु शान्तिं भगवान् जिनेन्द्र। ॐ ओम ह्रीं जगत शांतिदास शांतिनाथाय नमः। सर्वोपद्रव शांतिं कुरु कुरु स्वाहा। जय। प्रथम नमो अरिहंतने द्वितीय सिद्ध जगदीश आचार्य वजाय नमो साधु नमामि जिनेन्द्र देवय अभिषेक विधि करुणे कल्याण नीरवृतनिरजरणीय त्रैलोक्य भव्यजन को सुख शांति देती स्वामी करुणा में जल से तुम्हारा। ओम ह्रीं श्रीं क्लीं ऐं मं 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 अं सं तं पं बं वं मं मं हं हं सं सं तं तं पं पं झं झं जिं जिं शिं जिं द्रां द्रां ह्रीं ह्रीं रावे रावे। ओम। करोमि स्वाहा। करोमि स्वाहा। सम्पूज्यानां निर्वाणानां यतिधन सामान्य तपोगणानां देशस्य राष्ट्रस्य कुलस्य शान्ति भगवान जिनेन्द्र करोतु, शान्ति भगवान जिनेन्द्र करोतु, शान्ति भगवान।